ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। पंचदश श्लोकः ततः उच्चारणं कुर्मः। अन्तर्दृग्दृश्ययोर्भेदम् अन्तर्दृश्ययोर्भेदम् बहिश्च ब्रह्म सर्गयोः आवृणोत्यपरा शक्तिः ता संसारस्य कारणम् साक्षिणः पुरतो भातम् लिंगम देहेन संयुतम् चितिच्छाया समावेशात् जीवस्यात् व्यावहारिकः अस्य जीवत्वमारोपात् साक्षिण्यप्यवभासते आवृतौ तु विनष्टायाम् भेदे भाते पयाति तत्
एवं यद्यपि अस्माकं स्वरूपं साक्षात् चैतन्यात्मघन स्वरूपमेव अस्ति, तथापि अहं स्वात्मानं स्वरूपतः किमर्थं न विजानामि, एतस्य पृष्ठतः किं कारणमस्ति, तत् कारणम् अवगतं चेत् स्वरूपबोधे सति पुनः आरोपितं यत् सुखं दुःखम् इत्यादिकम् अस्ति, सुख दुःखादिकं सर्वमपि तत् ज्ञाने सति, बोधे सति, बोधे सति इत्युक्ते, बोधः इत्युक्ते इदानीम् आत्म अनात्मनोः मध्ये यः भेदः न दृश्यते, सः भेदः स्पष्टः यदा भवति, इत्युक्ते आत्मस्वरूपबोधः यदा भवति, तदा एव सः भेदः स्पष्टः भवति। किं सत्यं किं मिथ्या, कः आत्मा कः अनात्मा, किं चेतनं किं जडं, किं वास्तविकं किम् अवास्तविकम् इति बोधः भवति। बोधे सति पुनः आरोपतया यत् किमपि अस्ति तत्सर्वं न तिष्ठति इति वास्तविकता अस्ति। एतत् ज्ञातं चेत् अस्माकं ध्यानस्थितिः संभवति। यतोहि केवलम् आत्मनः परोक्षावबोधनेन, परोक्षतया ज्ञानेन कार्यं न संभवति। संसारात् विमुक्तिः आत्मनः अपरोक्षतया ज्ञानेन एव भवति, न तु परोक्ष ज्ञानेन। ब्रह्मास्ति चैतन्यमस्ति इति एतावता मात्रेण संसार निवृत्तिः न भवति। संसार निवृत्तिः तदा एव भवति यदा अहमेव तत् चैतन्यघनं चैतन्यं ब्रह्म इति यदा एवं बोधः भवति तदा एव संसारस्य निवृत्तिः भवति। अतः तन्निमित्तं विचारार्थम् अत्र विचारप्रक्रियायाम् एतत् दर्शितं मायायाः द्विधा शक्तिः अस्ति, आवरणरूपा शक्तिः, विक्षेपरूपा शक्तिः। आदौ विक्षेपरूपा शक्तिः किं करोति इति सा शक्तिः दर्शिता। अनन्तरम् आवरणरूपा शक्तिः किं करोति तस्य वर्णनं प्रचलति। आवरणरूपा शक्तिः अंतर्दृष्टिम् आवृणोति, बाह्यदृष्टिमपि आवृणोति। बाह्यदृष्टिम् आवृणोति इत्युक्ते बहिः विद्यमान परमात्मा अधिष्ठान चैतन्यं यस्मिन् एतत् जगत् प्रतीयते तत्र जगतेव दृश्यते। यतोहि परमात्मनः आवरणं जातमस्ति, चैतन्यम् आवृतमस्ति इत्यस्मात्। तथैव अन्तः अपि, अन्तः इत्युक्ते देहमधिकृत्य बहिः, देहमधिकृत्य अन्तः। अतः देहमधिकृत्य इत्युक्ते कार्यकरण संघातम् अधिकृत्य तत्र पश्यामः चेत् तत्रापि सा एव स्थितिः अस्ति इति उक्तम्। इत्युक्ते चैतन्यस्य आभासः, अर्थात् चैतन्यं विद्यमानमस्ति, आभासः तदा एव संभवति यदा सूक्ष्मदेहः भवति। सूक्ष्मदेहं विना आभासः न संभवति। उदाहरणं यथा दर्पणं विना प्रतिबिंबनं न संभवति। परन्तु दर्पणः नास्ति इत्युक्ते जगत् नास्ति इति न, जगदस्ति।
परंतु जगतः प्रतिबिंबनार्थम दर्पणः यथा आदर्शः तद्वत् चैतन्यं तु अस्ति, परंतु चैतन्यस्य आभासार्थम अंतःकरणम् अपेक्षितं भवति। अतः अंतःकरणम् अस्ति, चैतन्यम् अस्ति, तदा चैतन्यस्य आभासः स्वाभाविकतया अस्ति। अतः आभासमधिकृत्येव व्यवहारः आरभ्यते। यदा व्यवहारः आरभ्यते तदा साभासकं चैतन्यम् एव तत्र व्यावहारिकः जीवः इति उच्यते इति दर्शितम्। इदानीं व्यावहारिकः जीवः एषः यः उच्यते तस्य कारणं किमस्ति? सम्बन्धं प्राप्य अंतःकरणस्य चैतन्याभासस्य सम्बन्धं प्राप्य एव व्यावहारिकता तत्र अभवत्। सम्बन्धः यदि स्पष्टः अस्ति तर्हि अंतःकरणस्य के धर्माः, चैतन्याभासस्य के धर्माः इति स्पष्टं भवति। परन्तु तत्र भेदः स्पष्टः नास्ति। इत्युक्ते अंतःकरणं चैतन्याभासश्च इति उभयोः तादात्म्यकारणात् तत्र अहङ्कारः उत्पन्नः अस्ति। अतः द्वयोः मध्ये यदि भेदः स्पष्टः भवति तर्हि भेदे स्पष्टे सति किं भविष्यति? भेदे स्पष्टे सति तत्र अहं कः इति इत्युक्ते साक्षी चैतन्यम् इति यदा स्पष्टं भवति तदा यं साक्षी चैतन्यम् अथवा यत् साक्षी चैतन्यम् अधिकृत्य व्यावहारिकता इति आरोपिता आसीत् सः आरोपः निर्गच्छति। अतः तत्र उक्तम् आवृतौ तु विनष्टायां भेदे भाते सति। भेदः स्पष्टः भविष्यति। यदा भेदः स्पष्टः भविष्यति तर्हि परिणामतः किं भविष्यति? चैतन्यं साक्षी अहम् इति स्पष्टः भविष्यति। स्वस्य साक्षी स्वरूपं स्पष्टं भविष्यति तदा इति उक्तम्। इदानीं यथा अत्र अन्तः दृक्दृश्ययोः अभेदत्वात् व्यावहारिकता प्राप्ता आसीत्, विचारेण तस्य स्पष्टता इति अवबुध्यते। तथैव बाह्य जगति अपि बाह्यदेशे अपि सा एव स्थितिः अस्ति। अतः तां स्थितिम् इदानीम् अग्रिम श्लोकद्वारा निरूपयति आचार्याः। तथा सर्गब्रह्मणोश्च भेदमावृत्य तिष्ठति या शक्ति तद्वशात् ब्रह्म विकृतत्वेन भासते। तथा सर्वब्रह्मणोश्च भेदमावृत्य तिष्ठति या शक्तिस्तद्वशात् ब्रह्म विकृतत्वेन भासते। तथा सर्ग ब्रह्मणोः च भेदम् आवृत्य तिष्ठति या शक्तिः तद्वशात् ब्रह्म विकृतत्वेन भासते। तथा अर्थात यथा यथा आत्मसंबंधे साक्षी संबंधे अस्माकं वैयक्तिकम् उपाधिम् अधिकृत्य अस्माकं विषये यथा अस्ति, यथा पूर्वं वर्णितम्,
तथैव तद्वतेव इत्युक्ते यथा अन्तः अन्तर्देशे तथैव बहिः बाह्ये अपि इति सूचयितुम् उक्तं। तथा बाह्ये इत्युक्ते किम्? सर्ग ब्रह्मणोः मध्ये। सर्ग ब्रह्मणोः, सर्गः इत्युक्ते सृष्टिः, जगत्, ब्रह्माण्डं सम्पूर्णं, ब्रह्म अर्थात ब्रह्म च जगत् च इत्यनयोः मध्ये एषा शक्तिः। का शक्तिः? मायायाः अपरा आवरणरूपा शक्तिः किं करोति? भेदमावृत्य तिष्ठति। कुत्र? जगति ब्रह्मणि इत्यनयोः मध्ये, जगच्च ब्रह्म च इत्यनयोः मध्ये। इत्युक्ते ब्रह्म यथावत् न प्रतीयते, जगत् तु प्रतीयते। जगत् न प्रतीयते इति नास्ति, परन्तु अधिष्ठानं ब्रह्म अपि यदस्ति तदपि प्रतीयेत खलु, परन्तु तन्न प्रतीयते। अतः ऐक्यमत्र जातमस्ति। इत्युक्ते ब्रह्म नास्ति इति न, ब्रह्म तु अस्ति, अधिष्ठानं ब्रह्म अस्ति, तद्विना जगतः स्थितिः एव न संभवति। तथापि अस्ति यद्विना न संभवति, अर्थात जगतः प्रतीतेः मूलं यदि पश्यामः चेत् ब्रह्म एव अस्ति। ब्रह्म विना जगतः प्रतीतिः न संभवत्येव, परन्तु मूलमेव न दृश्यते। मूलमेव न दृश्यते इत्युक्ते किमर्थं? यतो हि द्वयोः मध्ये यः भेदः अस्ति तं भेदम् एषा मायायाः आवरणरूपा आवृत्तिरूपा शक्तिः आवृत्य तिष्ठति। एतस्मात् कारणात्, अतः तद्वशात्, तद्वशात् इत्युक्ते एषा या शक्तिः आवरणरूपा शक्तिः आवृत्य तिष्ठति, तस्मात् कारणात् ब्रह्म भासते। न भासते इति नास्ति, परन्तु यथात्मतया न भासते, याथात्म्यं तत्र नास्ति। तदपेक्षया किमस्ति? भिन्नरूपेण प्रतिभाति। उदाहरणं यथा सर्पः, रज्जुः। रज्जुः रज्जुरूपेण न प्रतीयते, परन्तु सर्परूपेण प्रतीयते। सर्परूपेण प्रतीतिः यस्याः अस्ति सा रज्जुरेव अस्ति, परन्तु रज्जुरूपेण नास्ति, तस्य स्थाने किमस्ति? सर्परूपेण अस्ति इति प्रतीतिः। अत्र पश्यामः, सर्ग ब्रह्म इत्यनयोः विषयः अस्ति। सृष्टिः अनन्तरं ब्रह्म। वयं जानीमः, तत्त्वबोधे प्रकरणम् आगतमासीत् सृष्टिप्रक्रियायाम्। उपनिषत्सु अपि उच्यते, तस्माद्वा एतस्मादात्मनः आकाशः सम्भूतः, आकाशात् वायो, वायोरग्निः, अग्नेरापः, अद्भ्यः पृथिवी, पृथिव्यः ओषधयः इत्यादि रूपेण। इत्युक्ते तस्माद्वा एतस्मात्, तस्मात् इत्युक्ते तत् ब्रह्म यदुच्यते तत्, अथवा एतदर्थात् एतदात्मस्वरूपं ब्रह्म। आत्मनः, एतस्मात् आत्मनः वा तस्मादात्मनः, तस्मात् वा एतस्मात्, वकारेण किमुच्यते? द्वयोः अभेदः निर्दिश्यते। इत्युक्ते आत्मा ब्रह्म इत्यनयोः मध्ये भेदः नास्ति, एकमेव इति एवं निर्देष्टुमुक्तम्। तस्मात् इत्युक्ते परब्रह्मणः, परमात्मनः। आकाशः, आकाशादिदम्, आकाशादिकं सर्वमपि, आकाशादारभ्य सम्पूर्ण सृष्टिः जाता अस्ति। इत्युक्ते अधिष्ठानं ब्रह्म एव। तस्मात् ब्रह्मणः,
तस्मात् ब्रह्मणा इत्युक्ते मध्ये अस्माभिः सम्बन्धः द्रष्टव्यः माया शक्ति द्वारा। निर्गुण निराकारः परमात्मा यदा आकारं प्राप्नोति इत्युक्ते साकारः भवति तदा साकारतां प्राप्तुं माया आवश्यकी भवति। यतोहि परमात्मा स्वयं निर्गुणः, सृष्टिः गुणात्मिका अस्ति, त्रिगुणात्मिका। अतः त्रयः गुणाः तु मायायाः माया द्वारा एव संभवति। परन्तु ब्रह्म यदा सृष्टेः कारणमिति उच्यते तदा ब्रह्म त्रिगुणात्मकत्वेन अथवा माया शक्ति रूपेण विकारं प्राप्नोति इति नास्ति। ब्रह्म विकारं प्राप्नोति इति नास्ति। अतः सृष्टिः त्रिगुणात्मिका अस्ति। त्रिगुणात्मिका सृष्टिः एव इत्युक्ते विकारात्मिका सृष्टिः एव। सृष्टेः एतद् यत् स्वरूपं भिन्न भिन्न स्वरूपं तदेव उच्यते विकारः। विकारः विकृतिः। विकृतिः इति पदस्य अर्थः ज्ञातव्यः, अन्यथा विकारः इति सम्यक् नावगतश्चेत् मनसि भिन्नः अर्थः सम्भवति। अतः कृतिः, कृतिः इत्युक्ते कार्यं, कृतिः इत्युक्ते कार्यं, कृधातोः रूपम् अस्ति कृतिः। विकृतिः विशेषेण अथवा विविधेन, विविधतया, विविधेन, विशेषेण, विविधरीत्या, बहुप्रकारेण इत्यर्थः। एषा या कृतिः सा एव उच्यते विकृतिः। अर्थात विविधं रूपं यस्य भवति, विकृतिः एव विकारः। विकारः इत्युक्ते यदा उच्यते तदा विविध रूप दृष्ट्या एव शब्द प्रयोगः अस्ति, न तु दुर्गंध दृष्ट्या इति अवगन्तव्यम्। अतः ब्रह्म परमात्मा स्वयं अविकृतः अस्ति। तस्मिन् विकारस्य संभावना अपि नास्ति। तदेव ब्रह्म परमात्मा जगतः कृते मूलं कारणमस्ति। अर्थात तस्मिन् ब्रह्म परमात्मनि एव ब्रह्मांडं संपूर्णं जगत् संपूर्णं दृश्यते प्रतीयते। अतः अधिष्ठानं परमात्मा इति उच्यते। ब्रह्म चैतन्यमेव अधिष्ठानमस्ति। अतः अधिष्ठानं ब्रह्म चैतन्यं तदेव चैतन्यं यदा विविधेन भाति, यतोहि एकमेवाद्वितीयं चैतन्यमेव अस्ति। विविधेन भानं भवेत् तदर्थं किम् आवश्यकं भवति? तदर्थं बहवः अनेके अंशाः रूपाणि आवश्यकानि सन्ति, यथा पर्वतरूपेण, जलरूपेण इत्यादि रूपेण। एवं ब्रह्म चैतन्यमिति एकं, विविध रूपेण यत् प्रतिभाति तदेकं। तदेकं चेत् एकमेवाद्वितीयम् अद्वयं न अन्यत् किमपि नेह नानास्ति किंचन इति श्रुतिः वदति। तर्हि तस्य पृष्ठतः कारणं किमस्ति? एतत् प्रतीयते इति तावदेव, न तु वास्तविकम्। इत्युक्ते एतत् जगत् संपूर्णं काल्पनिकमस्ति इति ज्ञातव्यं भवति। परन्तु स्मरणीयं भवति, कल्पना इत्युक्ते मनुष्य कल्पना इति एका, अनन्तरं प्रजापति कल्पना, ब्रह्माजी तस्य कल्पना इति एका, मनुष्यस्य आयुः इति एकं, प्रजापतेः आयुः इति एकम्। अतः कल्पना कल्पनासु भेदः अस्ति, अथवा द्वयोः द्विविध कल्पनयोः, जीवकल्पना ब्रह्मकल्पना इत्यनयोः कल्पनयोः मध्ये अपि भेदः ज्ञातव्यः।
अतः एकस्य कालदृष्ट्या कल्पना दीर्घा, अपरस्य कालदृष्ट्या कल्पना लघु। अतः मनुष्यस्य कालदृष्ट्या कल्पना इति ब्रह्मणः प्रजापतेः कालदृष्ट्या कल्पना इति भेदः। तस्मात् व्यावहारिकं जगत् इति उच्यते, अनन्तरं प्रातिभासिकं जगत् इति उच्यते। अस्माकं कृते यत् प्रातिभासिकम् अस्ति, वास्तविकतया ब्रह्मणः कल्पना अपि प्रातिभासिकमेव भवति इति शास्त्राणि वदन्ति इति एव अत्र ज्ञातव्यं भवति। अतः एतद् यत् जगत् भासते तत् जगत् यथा रज्जुः तत्र सर्प प्रतीतिः कल्पना मात्रमेव अस्ति, न तु वास्तविकं। तथैव अतः सर्प प्रतीतिः इति सर्प विकारः, यथा रज्जुः तत्र सर्प विकारः, तथैव अधिष्ठान चैतन्यं तत्र जगत् विकारः इति। अतः सर्पस्य अस्तित्वं किम्? रज्जुं विहाय सर्पस्य किमपि अस्तित्वं नास्ति। तथैव जगतः ब्रह्माण्डस्य अस्तित्वं किम्? चैतन्य घन परमात्मानं विहाय ब्रह्माण्डस्य अस्तित्वं, जगतः अस्तित्वं किमपि नास्ति। अर्थात् सर्पः यत् प्रतीयते रज्जुरेव इति, अर्थात् जगत् यत् प्रतीयते ब्रह्म एव इति। एतम् अंशं यदा गृह्णीमः तदा तदेव ब्रह्म। तस्मात् कारणात् यतो हि यथा रज्जुः सर्पः इत्यनयोः भेदः अस्पष्टः अस्ति, स्पष्टः नास्ति, भेदः न प्रतीयते, तद्वत् ब्रह्म जगत् इत्यनयोः भेदः स्पष्टः नास्ति, न प्रतीयते। परन्तु रज्जु सर्पयोः भेदः कदापि स्पष्टः न भविष्यति इति नास्ति, न भवति इति नास्ति। तथैव ब्रह्म सर्गस्य च सृष्टेः च भेदः स्पष्टः न भविष्यति इति नास्ति, विचारेण भविष्यति। अतः विचारार्थम् अत्र उच्यते इयं मायायाः अपरा शक्तिः भेदम् आवृत्य तिष्ठति। सर्गः सृष्टिः ब्रह्म द्वयोः मध्ये आवरणं कृत्वा तिष्ठति। यदा आवरणं कृत्वा तिष्ठति तदा एषा स्थितिः अस्ति। इत्युक्ते एवं यदि विचारः क्रियते तदा भेदः स्पष्टः भविष्यति। यदा भेदः स्पष्टः भविष्यति तदा किं भविष्यति इति अग्रिमश्लोकद्वारा निर्दिश्यते। अत्राप्यावृत्तिनाशेन अत्राप्यावृत्तनाशेन विभाति ब्रह्म सर्गयोः विभाति ब्रह्मसर्गयोः भेदस्तयोर्विकारः स्यात् भेदस्तयोर्विकारः सर्गेण ब्रह्मणि क्वचित् सर्गेण ब्रह्मणि क्वचित् अत्राप्यावृत्तिनाशेन विभाति ब्रह्मसर्गयोः भेदस्तयोर्विकारः ब्रह्मणि क्वचित्। अत्रापि, अत्रापि अर्थात यथा आंतरदेशे इत्युक्ते उपाधौ अस्माभिः विचारः कृतः आसीत्। जीवत्वस्य आरोपणं यत्र आसीत् तत्र विचारे कृते सति भेदे स्पष्टे जाते सति इत्युक्ते अधिष्ठानं चैतन्यम् अंतःकरणम्, अंतःकरणे जायमानं
अधिष्ठान चैतन्यस्य प्रतिबिंबनम् आभासः इति विचारः कृतः आसीत्। अतः अंतःकरणे जायमानं यत् प्रतिबिंबनम् अस्ति इत्युक्ते आभासः अस्ति, सः आभासः एव साक्षी चैतन्यम् इति अस्माभिः तत् विचारः कृतः आसीत्। तथैव अत्रापि यदि विचारः क्रियते इत्युक्ते ब्रह्म स्वयं रूपेण यथा अस्ति तस्य आभासः अपि रूपेण तथैव भविष्यति। दर्पणे आदर्शे अस्माकं मुखम् अस्माकमेव भविष्यति अथवा अन्यस्य, अथवा अस्माकं मुखे अन्यस्य मुखं योजयित्वा भविष्यति, नास्ति खलु। दर्पणे आदर्शे अस्माकं मुखं चेत् अस्माकमेव भविष्यति, न तु तत्र गजस्य मुखं स्थापितं भविष्यति, न च अश्वस्य न च सर्पस्य, अथवा मुखद्वयं मुखत्रयं वा न भवति, एकमेव। इत्युक्ते आभासः प्रतिबिम्बः अपि प्रतिबिम्बनं यदुच्यते तत् बिम्बस्यैव भासस्य एव, इत्युक्ते मुख्य चैतन्यस्य एव तत्र आभासः अस्ति, भासः अस्ति। एवं स्वरूपभेदः तस्मिन् नास्ति, परन्तु चैतन्यस्य तु संगः न भवति अंतःकरणेन सह। संगः कस्य भवति? संगः तु आभासस्य भवति। आभासम् अधिकृत्यैव व्यवहारः, तत्र व्यावहारिकत्वम् आपाद्यते, प्राप्यते। अतः आभासः यः अस्ति सः अहम् इति उच्यते। सः अहं मूलतः स्वरूपतः आत्मा एव चैतन्यमेव, तदेव यत्र आत्मा इति उच्यते तदेव चैतन्यमिति। अतः चैतन्यम् एव अत्र यदा प्रमातृदृष्ट्या व्यवहारदृष्ट्या व्यवह्रियते तदा सः एव साक्षी इति उच्यते। अतः यथा पूर्वं तथैव अत्रापि अवगन्तव्यम्। अत्रापि किमस्ति? दृश्यते सर्वं जगत् संपूर्णं। संपूर्णं यद् जगत् दृश्यते अर्थात सृष्टिः सर्गः एषः यः अस्ति, एतत् संपूर्णम् अपि कुत्र प्रतीयते? परमात्मनि ब्रह्मणि इति पूर्वं यथा उक्तम्। अत्र यदा विचारं कुर्मः, प्रतीयमानं जगत् इत्युक्ते नदी पर्वतादिकं सर्वं परमात्मा कुतः आनयति? कस्मात् स्थानात् आनयति? कस्य समीपतः आनयति? न कुतश्चित् न कस्माच्चित् न कस्यापि समीपतः। तर्हि कुतः? प्रश्नः भवति, न कस्यापि समीपतः न कुतश्चित् न कस्माच्चित् चेत् कुतः? दृश्यते खलु। तदा परमात्मा एव एतस्य संपूर्णस्य ब्रह्माण्डस्य प्रतिपदार्थस्य कारणमस्ति। यथा घट निर्माणाय मृत्तिका कारणं भवति, तथैव जगत् निर्माणाय भिन्न भिन्न रूपेण दृश्यमानं सर्वमपि यद्यपि भिन्न भिन्नम् अस्ति, परन्तु तस्य कारणं तु मूलतः एकमेव अस्ति, परमात्मा। अतः परमात्मा स्वतः एव एतानि सर्वाणि वस्तूनि स्वयमेव एतेषां वस्तूनां निर्माता अपि। इत्युक्ते परमात्मा स्वयमेव वस्तुरूपेण स्वयमेव भिन्न भिन्न रूपेण। अतः भिन्न भिन्नानि रूपाणि भिन्न भिन्न पदार्थाः सर्वमपि परमात्मा एव।
निर्माणकर्ता अपि परमात्मा एव। अतः शास्त्रेषु उच्यते अभिन्न निमित्त कारणमस्ति। अभिन्न निमित्त कारणम् इत्युक्ते उपादान कारणं निमित्त कारणम् उभयमपि इति एकेन वाक्येन वदामि चेत् अभिन्न निमित्तोपादान कारणं परमात्मा इति। मेटेरियल अपि परमात्मा, तस्य निर्माणकर्ता अपि परमात्मा। अतः प्रतीयमानं सर्वं किमस्ति, यथा पुनः तदेव दृष्टान्तं पश्यामः। रज्जुसर्पः, सर्पः कुतः आनीतः, कुतः आगतः, कुत्र गतः, तथैव सृष्टिः कुतः आगता, सर्पः कुत्र तिष्ठति, कुत्र वर्तते, रज्जुः, रज्जुतः एव सर्पः, पुनः कुत्र अस्ति, रज्जुरस्ति, तदेव सर्पः, पुनः कुत्र गच्छति, रज्जुरस्ति, तस्मिन्नेव गच्छति, अन्यत्र कुत्र गच्छति, कुत्रापि गच्छति इति न दृश्यते खलु, तत्रैव अस्ति। अर्थात् तत् रज्जुरेव तत् रूपेण प्रतीयते स्म। यदा आरभ्य प्रतीति तदा तस्य उत्पत्तिः, यावत् कालं प्रतीति तावत् कालं स्थितिः, यदा अप्रतीतिः इत्युक्ते लयः तदा तस्मिन्नेव लयः। तथैव विचारं कुर्मः चेत् अत्रापि परमात्मा ब्रह्म चैतन्यमेव अधिष्ठानमिति उच्यते। एतदेव अधिष्ठान चैतन्यं यदा जगद्रूपेण सृष्टिरूपेण प्रतीयते तदा अभिन्न निमित्त कारणं यदा उच्यते तदा एतत् सर्वं यत् आनीतं तद् इत्युक्ते किं, परमात्मा किम् एक लघुरूपेण कुंभकार रूपेण तत्र स्थित्वा निर्माणं करोति। संपूर्णं ब्रह्माण्डं यदस्ति तत् तदेव परमात्मा इति न, ब्रह्माण्डं तस्मिन् परमात्मनि अस्ति इति यदा उच्यते तदा परमात्मानं विहाय अन्यत् किमपि नास्ति, यत् किमपि प्रतीयते तत् परमात्मनि एव प्रतीयते इत्यर्थः। एवं चेत् परमात्मा तस्मिन् परमात्मनि एव एषा प्रतीतिः इति बोधः यदा प्राप्तः इत्युक्ते जगत् कुतः आगतं, परमात्मा एव जगद्रूपेण, न तु परमात्मा किमपि एकं भाण्डमस्ति तस्मिन् भाण्डे एकैकं तथा तस्मात् यथा ऐन्द्रजालिकः किं करोति, एकं प्रकोष्ठं रचयति, एकां पेटिकां रचयति, अनन्तरं पेटिकायां हस्तं स्थापयित्वा ततः गजं निष्कासयति, हस्तं निष्कासयति, तथा परमात्मा करोति इति नास्ति। तदेव तत्र प्रतीयते, परमात्मा एव तद्रूपेण प्रतीयते इत्यर्थः। अतः अत्रापि वास्तविकतया परमात्मनः स्वरूपबोधः यदा भवति इत्युक्ते एतद्यत् प्रतीयते तत् प्रतीतिमात्रमेव अस्ति इति यदा बोधः भवति तदेव तत्र मायाशक्तेः आवरणं यदस्ति, यस्मात् कारणात् अस्माभिः परमात्मा एव एतद्रूपेण प्रतीयते इति नावबुध्यते। आवरणेन विचारेण आवरणभङ्गः भवति, आवरणनाशः भवति। यदा आवरणनाशः भवति तदा तत् सम्भवति। अतः अत्रापि आवृत्तिनाशेन विचारद्वारा आवरणनाशेन ब्रह्म सर्गयोः भेदः विभाति। ब्रह्म सर्गः ब्रह्म च सर्गश्च द्वयोः मध्ये एषः यः भेदः स्पष्टः भवति। भेदः स्पष्टः भवति इत्युक्ते अधिष्ठानं चैतन्यं, तस्मिन् अधिष्ठान चैतन्ये प्रतीयमानं जगत्, एतत् सम्पूर्णमपि जगत् ब्रह्मणः यत् स्वरूपमस्ति तस्मिन् स्वरूपे मायायाः आवरण कारणात् स्वरूपबोधः नास्ति,
तत्र एव किं प्रतीयते भिन्न भिन्न रूपाणि प्रतीयन्ते इति। एवं आवृत्तिनाशेन भेदः विभाति। यदा भेदः विभाति तदा किम् अवगन्तव्यम्? दृश्यमानं सम्पूर्णमेतद् यत् जगदस्ति तयोः विकारः स्यात्। अर्थात तयोः ब्रह्मसर्गयोः विकारः स्यात् इति यदा उच्यते तदा विचारेण किम् अवबुद्धम्? ब्रह्म तु स्वयं अविकृतमस्ति, परमात्मा तु अविक्रियः अस्ति। परमात्मनि विकारः न संभवति, विकारः नास्ति एव। तदा अयं विकारः परमात्मनि एव यत् विकृतत्वेन विविधेन प्रतीयते तद् आवरण शक्त्या, आवरणं पुनः मायायाः विक्षेप शक्त्या प्रतीतिः इति आरम्भे उक्तमासीत्। विक्षेप शक्तिस्लिंगादौ ब्रह्म शक्तिः लिंगादौ ब्रह्माण्डान्तं जगत्सृजेत् इति पूर्वम् उक्तमासीत्। अतः इति कार्यम्। एवं परिणामतः विचारं कुर्मः चेत् तयोः मध्ये एषः यः विकारः अस्ति सः विकारः सर्गे न तु ब्रह्मणि क्वचित्। अर्थात सर्गे एव अयं विकारः इत्युक्ते सृष्ट्यां मायायामेव अयं विकारः न तु ब्रह्मणि। ब्रह्म परमात्मनि अयं विकारः नास्ति। इदानीं प्रश्नः उद्भवति, ब्रह्म परमात्मनि विकारः नास्ति, ब्रह्म परमात्मनि यदा विकारः नास्ति पुनः ब्रह्म परमात्मनि एव सर्वं प्रतीयते, ब्रह्म परमात्मनि एव सर्वं प्रतीयते। इदानीं एषा या स्थितिः अस्ति अत्र कथं वास्तविकताम् अवगच्छामः? अस्माकं कृते तु कष्टकरमेव अस्ति। यतोहि आवरणनाशः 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 इति उच्यते। आवृत्तिनाशेन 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 आवरणनाशः कथं भवेत्? आवृत्तिनाशः कथं भवेत्? ब्रह्म तु स्वयं यथा एक सृष्टिः जगत् सर्गः सर्वं दृश्यते तथा तो ब्रह्म न दृश्यते। बोधः कथं, विचारः कथं करणीयः? इदानीं विचारार्थम् अग्रिम श्लोकं निर्दिशति। एषा एव अस्ति विचार प्रक्रिया श्लोकः अस्ति। अर्थात प्रक्रियायाः विचारं कारयति। अतः प्रक्रियार्थं कथं केन प्रकारेण विचारः करणीयः, कथम् एतत् प्रतीयते इति जगतः एव दृष्टान्तम् अधिकृत्य जगतः एव बाधः क्रियते। जगति विद्यमानं दृष्टान्तं स्वीकृत्य तस्य यथा बोधः भवति तथैव जगतः बाधः अत्र संभवति। यथा रज्जुसर्पः इति दृष्टान्तम् अधिकृत्य सर्पः मिथ्यास्ति इति बोधः क्रियते। सर्पः सर्पः केवलं प्रतीयते, प्रतीति मात्रमेव अस्ति। वास्तविकतया सर्पस्य अस्तित्वं किमपि नास्त्येव। यदस्ति तत् रज्जु मात्रमेव अस्ति इति। तद्वत् जगतः सर्वमपि रूपम् अधिकृत्य तस्य एकैकस्य रूपस्य यदि विचारं कुर्मः चेत् परमात्मा मात्रमेव कथं संभवति इति अत्र निर्देष्टुम् अग्रिम श्लोकम् आचार्यः सूचयति। अस्ति भाति प्रियं रूपम् अस्ति भाति प्रियं रूपम् नाम चेत्यं शपञ्चकम् नामचेत्यं प्रपञ्चकम् आद्यत्रयं ब्रह्मरूपम् आद्यत्रयं ब्रह्मरूपम् जगद्रूपं ततो द्वयम् जगद्रूपं ततोऽद्वयम् अस्ति भाति प्रियं रूपम् नामचेत्यं प्रपञ्चकम् आद्यत्रयं ब्रह्मरूपम्
जगज्जगद्रूपं तत्त्वमयम्। इम्पोर्टेंट श्लोकः अस्ति। वारं वारं दृष्टान्ते सर्वत्र आगच्छति, अतः कंठस्थीकृतं चेत् उत्तमम्। मध्ये मध्ये प्रष्टुं शक्नोमि यदा प्रसङ्गः आगच्छति कः श्लोकः इति। द्वित्राः श्लोकाः तथा सन्ति। प्रथमः श्लोकः इति आसीत्, वारं वारम् आगच्छति सर्वत्र दृष्टान्तत्वेन। तथैव अन्यः एकः जीवः इति, तत्कथम् अधिष्ठान चैतन्यम् इत्यादि। चैतन्यं यदधिष्ठानं लिङ्गदेहस्य पुनः एतस्मिन् नास्ति, परन्तु वारं वारम् आगच्छति। तथैव अत्रापि अस्ति भाति प्रियं रूपम् इति श्लोकः अपि तथैव अस्ति। अतः सर्वे कंठे स्थापयन्तु, इत्युक्ते मनसि स्थापयन्तु। सरलमस्ति, एकैकं पदम्। अस्ति, भाति, प्रियं रूपं, नाम च इति अंशपञ्चकम्। आद्यत्रयं ब्रह्मरूपं जगद्रूपं ततः द्वयम्। किञ्चित् शब्दान् इतस्ततः कुर्मः, अन्वयः भवति। अस्ति, भाति, प्रियं रूपं, नाम च इति अंशपञ्चकम्। एतेषु अंशपञ्चकेषु, एतेषु पंचसु अंशेषु अर्थात अंशपञ्चके आद्यत्रयम् ब्रह्मरूपम् ततः द्वयं जगद्रूपम् इति अन्वयः। अर्थः बहु सरलः अस्ति। अस्ति इति एकं, भाति इति द्वितीयं, प्रियम् इति तृतीयं, रूपम् इति चतुर्थं, नाम इति पंचमम्। एते पंच अंशाः सन्ति। इदानीं जगति एकमपि उदाहरणं स्वीकरोतु। यथा विवेकः। विवेकः अस्ति, अस्ति खलु? अस्ति। विवेकः भाति इत्युक्ते विवेकः अस्ति इति ज्ञानं भवति खलु? अस्ति इति ज्ञानं भवति, तद् ज्ञानमेव अस्ति भानम्, अर्थात भाति। विवेकः अस्ति, विवेकः भाति इत्युक्ते विवेकः प्रतीयते, विवेकस्य बोधः भवति। अनन्तरं विवेकः प्रियः, प्रियः अस्ति। विवेकः इति विवेकस्य नाम, विवेकस्य अमुकं रूपम्। इदानीं जगति एक किमपि स्वीकुर्मः। एकं लघुरूपेण अथवा बृहद्रूपेण, यथा भारतम् इति, भारतम् इति भारतदेशः, भारतदेशः अस्ति, अस्ति खलु? भारतदेशस्य ज्ञानं भवति, बोधः भवति। भारतदेशः भाति। भारतदेशः प्रियः। भारतदेशस्य किमपि एकं रूपम् अस्ति। भारतदेशस्य भारतमिति नामपि अस्ति। देशरूपेण स्वीकृतं चेत्, पदार्थरूपेण स्वीकुर्मः। पदार्थरूपेण स्वीक्रियते चेत् अत्र माला, माला अस्ति, अस्ति खलु? माला इति ज्ञानं भवति, ज्ञानमपि भवति। माला भाति, माला प्रिया, आनंददायिका अस्ति। अतः
मया ध्रियते, मम कृते आनन्दरूपेण आनन्दरूपिका अस्ति। अस्ति, भाति, प्रियता इति त्रयम्। माला इति नाम अथवा माला येन निर्मिता रुद्राक्षेन, तर्हि रुद्राक्षमिति नाम रुद्राक्षमाला। मालायाः रूपमपि अस्ति। पंच अंशाः भवन्। किमपि स्वीकुर्मः, जगति सर्वमपि टेबल अस्ति, टेबल भाति, टेबल प्रियम, टेबल इति नाम तस्य किमपि रूपम्, आकारः, चतुष्कोणाकारः, लम्बाकारः, ऊर्ध्वाकारः वा किमपि, एकमपि उपनेत्रम्, उपनेत्रमिति अस्ति, उपनेत्रं भाति, उपनेत्रं प्रियं द्रष्टुं पठितुम्, उपनेत्रम् इति नाम उपनेत्रस्य रूपमपि अस्ति। जगति सर्वपदार्थानां, सर्वेषु पदार्थेषु एते पंच अंशाः सन्ति खलु। पंच अंशान् विहाय किमपि अस्ति भवितुमर्हति। उदाहरणं यथा मनः अस्ति, मनः भाति। कथं भाति? चक्षुद्वारा, त्वगिन्द्रिय द्वारा, टेबल तु भाति चक्षुरिन्द्रिय द्वारा। यदि कश्चन प्रज्ञाचक्षुः अस्ति, चक्षुरिन्द्रियं नास्ति, तर्हि त्वगिन्द्रिय द्वारा भाति, स्पर्श द्वारा। परंतु मनः, यह चक्षुष्मान अस्ति तस्यपि भाति, यह प्रज्ञाचक्षुः अस्ति तस्यपि भाति, उभयस्यपि प्रतीयते खलु। न भाति इति नास्ति। अतः साक्षी भाष्यम् इति उच्यते। इंद्रिय भाष्यम अर्थात प्रमाणादि द्वारा भाष्यम, अनंतरम साक्षी भाष्यम इति उच्यते। साक्षी भाष्यम अस्ति मनः बुद्धिः सर्वमपि इत्युक्ते कदाचित् रूपम इति स्पष्टतया स्थूलं नास्ति इति कारणात् न दृश्यते, परंतु तस्य रूपं तु अस्ति। अतः मनः अपि अंतःकरणस्य वृत्तिः, वृत्तिरूपम् अस्ति मनः, इत्युक्ते द्रवरूपम् अस्ति मनः, तदाकारेण अस्ति मनः। एवं बुद्धिरपि। अतः कदाचित् स्थूलता नास्ति चेदपि तस्य रूपं तु भवति। अन्यथा सुखम दुखम इति कथम अनुभूयते? सुखम अस्ति खलु, अस्ति, अतः जनाः हास्यं कुर्वन्ति, प्रसन्नाः भवन्ति, सुखस्य कृते प्रयत्नं कुर्वन्ति। दुःखम अस्ति खलु, अतः तस्मात् दुःखं नागच्छेत्, दुःखं न भवेत्, तदर्थं प्रयासं कुर्वन्ति। अतः सुखस्य दुःखस्य आकारः अस्ति, अतः सुखाकार वृत्तिः, दुःखाकार वृत्तिः। मनसि एषः एकः आकारः प्राप्यते, सः आकारः इत्युक्ते सा वृत्तिः आनंदं जनयति, सुखं जनयति, अतः सुखाकार वृत्तिः उच्यते। दुःखं जनयति, अतः दुःखाकार वृत्तिरिति उच्यते। इत्युक्ते तदाकारः अस्ति। भेदः अस्ति। यथा जलम् अस्ति, जलं यदि घटे स्थापयामः घटाकारतां प्राप्नोति, चषके स्थापयामः चषकाकारः भवति। नद्यां चेत् नद्याकारः भवति, नदी इव लम्बाकारः।
इत्युक्ते एवं सर्वेषां पदार्थानां तत्र तत्र तद्वत् आकारापत्तिः भवति, आकारस्य बोधः भवति। अतः आकारः सर्वेषाम् अस्ति इति अस्माभिः बोद्धव्यम्। आहत्य विषयः स्थूलः वा सूक्ष्मः वा तस्य आकारः भवति। एतस्मात् कारणात् एव ब्रह्मज्ञानार्थम् अपि यदा ब्रह्मचिन्तनं क्रियते, ब्रह्मवृत्तिः यदा भवति, तदा किम् उच्यते? ब्रह्माकार वृत्तिः। ब्रह्माकारः, ब्रह्मणः आकारः नास्ति, तथापि ब्रह्माकार वृत्ति इति उच्यते। इत्युक्ते मनसि ब्रह्मणः स्वरूप चिन्तनं यदा क्रियते, तद् ब्रह्मणः एतद् यत् स्वरूपम् अस्ति तदेव चिन्तनं, तत् स्वरूप बोधः, तदेव तस्य आकारः इति उच्यते। चिन्तनम् इति अंतःकरणस्य विषयः अस्ति, मनसः बुद्धेः विषयः अस्ति, मनसा एव इदम् आप्तव्यम्, अतः उच्यते। अतः सा वृत्तिः इति ब्रह्माकार वृत्तिः उच्यते। यस्मिन् आकारः नास्ति तत्रापि ब्रह्माकार वृत्ति इति कथनस्य तात्पर्यं किमस्ति? मनसि ब्रह्मस्वरूप चिन्तनम् इति यदा क्रियते तदा एषा वृत्तिः, वृत्ति इत्युक्ते वारं वारम् एका एव वृत्तिः, केवलं ब्रह्मस्वरूपं, न तु भिन्न भिन्न रूपेण वृत्तीनां परिवर्तनम् इति। अतः एवम् एषा अस्ति प्रक्रिया। आहत्य विषयः स्थूलः वा सूक्ष्मः वा तत्र एते पंच अंशाः भवन्ति। स्पष्टम्? इदानीं पंचसु अंशेषु आद्यत्रयं ब्रह्मरूपम्, आद्यत्रयं ब्रह्मरूपम्। आद्यत्रयम् इत्युक्ते आदौ त्रयम् इति आद्यत्रयम्, आदौ भवः इति आद्यः। आद्यत्रयं किम्? अस्ति, भाति, प्रियम्। एतत् आद्यत्रयं किमस्ति? ब्रह्मरूपम्। ततो द्वयं, ततः तदनन्तरम् अवशिष्टं द्वयं किमस्ति? रूपं च नाम च इति जगद्रूपम्। इदानीम् एकैकस्य पदार्थस्य विचारः क्रियते। एकं पदार्थं स्वीकुर्मः, यथा वस्त्रम् इति स्वीकृतं। वस्त्रं किमस्ति? नाम। स्पष्टं? वस्त्रमिति नाम। इदानीं वस्त्रम् अस्ति, अस्ति। वस्त्रस्य भानं बोधः भवति, भाति। वस्त्रं प्रियं भवति, प्रियमस्ति। अतः प्रियमस्ति तस्मादेव जनाः सम्यक् सिलेक्ट कुर्वन्ति, चयनं कुर्वन्ति। उत्तमम् एतत् तत् तत्। वाराणसीम् आगत्य बनारसी शाटिकां स्वीकुर्वन्ति, तत्र सुवर्णमपि स्थापितं भवति, तादृशमपि भवति। इत्युक्ते तत् प्रियं, वस्त्रं प्रियम्। वस्त्रम् इति नाम, वस्त्रम् इति रूपम्। इदानीं वस्त्रम् एतद्यदस्ति, तस्य वस्त्रस्य सीवनं कृत्वा एकं कवर् कुर्मः। तूलिकायाः कवर् भवति। अनन्तरं तस्य वस्त्रस्य नाम किम् अभवत्? तूलिका आवरणं, कवर्। अथवा तस्य एव वस्त्रस्य कर्तनं कृत्वा स्यूतः निर्मीयते। इदानीं किम् उच्यते? स्यूतः। वस्त्रमासीत्, वस्त्रात् किम् अभवत्? स्यूतः। इदानीं स्यूतः, वस्त्रं पूर्वं किम् आसीत्? वस्त्रम्, इदानीं किमस्ति? स्यूतः। इत्युक्ते वस्त्रम् इत्यस्य
नाम परिवर्तनम् अभवत्। स्यूतः इति नाम आगतम्, तस्य इदानीं पुनः रूप परिवर्तनम् अभवत्, स्यूताकारः इति आगतम्। अर्थात तत्र परिवर्तनम् अभवत्। किं? नाम परिवर्तनम् अभवत्, रूप परिवर्तनम् अभवत्। वस्त्रम् अस्ति, पूर्वमासीत्, इदानीं किम् अस्ति? स्यूतः अस्ति। अस्ति इति समानम्, अस्ति इत्यत्र परिवर्तनं नास्ति। वस्त्रं भाति, पूर्वं भाति स्म, इदानीं स्यूतः भाति। भाति इति भानं, तत्र परिवर्तनं नास्ति। तत्रापि भानमासीत्, अत्रापि भानमस्ति। वस्त्रं प्रियं, स्यूतः प्रियः। इत्युक्ते वस्त्रेऽपि प्रियता आसीत्, स्यूते प्रियता। इत्युक्ते वस्त्रस्य नाम रूप परिवर्तनम् अभवत्, परन्तु वस्त्रस्य अस्ति भाति प्रियता इत्येतेषां मध्ये परिवर्तनं नास्ति। तात्पर्यं किमस्ति? यत्र परिवर्तनं भवति तत्सर्वं जगद्रूपम्, यत्र परिवर्तनं न भवति तत्सर्वं ब्रह्मरूपम्। स्पष्टम्? उदाहरणं यथा वृक्षः, वृक्षः अस्ति, वृक्षः भाति, वृक्षः प्रियः, वृक्षः इति नाम, वृक्षस्य रूपम्। इदानीं वृक्षः तं वृक्षं स्वीकृत्य कर्तयित्वा ततः अस्माभिः आसन्दः निर्मितः। वृक्षः तु विशालः आसीत्, अतः कपाटिका निर्मिता, उत्पीठिका निर्मिता, शय्या निर्मिता, बहुविध वस्तूनि निर्मितानि। अतः तस्य वृक्षस्य इदानीं किं किं परिवर्तनम् अभवत्? रूप परिवर्तनम् अभवत् खलु। यः वृक्षः इति वृक्षमात्रम् आसीत्, तस्य वृक्षस्य कति रूपाणि अभवन्? उत्पीठिका, आसन्दः, लघु उत्पीठिका, कपाटिका, द्वारः इत्यादि रूपेण भिन्न भिन्न नामानि अभवन्। पुनः तस्य आकारः अपि परिवर्तितः, परन्तु वृक्षः अस्ति, वृक्षः भाति, वृक्षः प्रियः, तस्य स्थाने इदानीं किम् अभवत्? उत्पीठिका अस्ति, उत्पीठिका भाति भाति, उत्पीठिका प्रिया। आसन्दः अस्ति, आसन्दः भाति, आसन्दः प्रियः इति अभवत् खलु। अतः एतत्त्रयं ब्रह्मरूपं, यस्य परिवर्तनं कदापि नास्ति, तत् ब्रह्मरूपम् अस्ति। यस्मिन् वारं वारं परिवर्तनं भवति तत् सर्वं जगद्रूपम्। एवम् एकैकं पदार्थम् अधिकृत्य भवन्तः काञ्चन दृष्टान्तानि चिन्तयन्तु। अग्रिमपर्याये वयम् एतस्मिन् विषये विस्तृतेन पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवाद स्वामी। धन्यवादः स्वामी। धन्यवादः स्वामी। ओम प्रणाम स्वामी जी, धन्यवाद। ओम प्रणाम स्वामी जी। ओम ओम नारायण। नमस्ते महोदय। प्रश्न अत्र भाति भाति इति स्थाने भासते इति भाति इति न स्वीकरणीयः वा? ज्ञानम् इति स्वीकरणीयं वा? अत्र भासते इत्यपि आत्मनेपदी रूपम् अस्ति, भाति इति परस्मैपदी रूपम् अस्ति। महोदय तदेव सत् चित् इति किल? अस्ति भाति इति एव सत् चित् इति।
हाँ, सत् सत् परन्तु तत्र प्रियं विषये कुत्रापि न आगच्छति किल गीतायां कुत्रापि आनन्दः, आनन्दः सच्चिदानन्दः तत्र अस्ति। सच्चिदानन्दः एव परमात्मनः नाम किल। अतः आनन्दः प्रियः इति आनन्दः एव प्रियः इत्युक्ते आनन्दः। अस्तु उत्तमं धन्यवादः। अत्र सामान्यवस्तूनि वयं स्वीकुर्मः चेत् भाति इत्यस्य अर्थः तत्र तु ज्ञानम् इत्येव स्वीकरणीयं वा तस्य ज्ञानं भवति इत्येव स्वीकरणीयं वा? आम्, सच्चिदानन्दविषये भाति इति अग्रिमकक्षायां अस्तु। अग्रिमकक्षायां तद्विषये आगच्छति सर्वेषां लाभाय भविष्यति। प्रियविषये अपि मम प्रश्नः आसीत्, अग्रिमवर्गे अहं पृच्छामि महोदय। धन्यवादः। शुभदिनं स्वामीजी। अस्तु। ओम ओम नारायण नारायण। भवतामपि वेकेशन् शुभं भवतु। वेकेशन् नास्ति। नास्ति। अस्तु सम्यक्। तर्हि मिलामः। ओम।